वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्। वक्त्रं क्वते सुरनरुरगनेत्रहारिणी शेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम्।